प्रदेशे कृष्णा गोदावरी मध्य प्रदेशे समस्त देवता ब्राह्मण हरिहर गुरुजन सन्निधौ अस्मिन् वर्तमान व्यावहारिकतांत्रमानेन स्वस्ति श्री विश्वावसुनाम संवत्सरे दक्षिणायने उत्तरतोः मार्गशीर्षमासे कृष्णपक्षे चतुर्थ्यां दिनवासरः अद्यवासरस्तु हिन्दुवासरे शुभनक्षत्रे शुभयोगे सुकन्यया विशेषप्रतिष्ठायां सुभद्रौ श्रीमान श्रीमतः गोत्रः निम्ननिरञ्जन निर्विकल्पनिरामयिलाख्यातभज्जारुषेय प्रवरान्विता परमशिवगोत्रोद्भवस्य श्री लक्ष्मी गणपति स्वामी देवता उद्दिश्य श्री लक्ष्मी गणपति स्वामी देवता प्रीत्यर्थं अस्य नमस्य गोत्रः सुपर्ण गोत्रस्य शिवराम नामधेयस्य अर्चना नामधेयस्य जलनी नामधेयस्य अक्षरा नामधेयस्य धर्मकुटुम्बस्य आत्रेय गोत्रस्य श्री साई सुष्मिता नामधेयस्य धर्मकुटुम्बस्य हर्कस गोत्रस्य पवन नामधेयस्य श्री साई सौरी नामधेयस्य धर्मकुटुम्बस्य वशिष्ठ महर्षि गोत्रस्य प्रसाद नामधेयस्य वन्दना नामधेयस्य धर्मकुटुम्बस्य श्रीवत्स गोत्रस्य वेंकट रामकृष्ण नामधेयस्य समीरा देवी नामधेयस्य वेंकट मोहन साई दर्शन नामधेयस्य धर्मकुटुम्बस्य वशिष्ठ महर्षि गोत्रस्य प्रदीप नामधेयस्य गायत्री नामधेयस्य धर्मकुटुम्बस्य अंतर्वे गोत्रनामस्य सह कुटुंबस्य सभातवस्य सर्वभद्रस्य आयुष्याभिवृद्ध्यर्थं अंदरू కూడా నమస్కారం చేస్తూ చెప్పండి మమ అస్మాకం సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్య అభివృద్ధి